दशवं नापद् प्रार्थने आद्येदिविद्येधि च कथ्यधेय या चोदयेद्बुद्धिमुपासकस्य ध्यायामि तामेव सदाभि सदाभिसर्वसैतन्यरूभां भवमोचनीं त्वां सर्वैस्सर्वसैतन्यरूभां तामात्यां विद्यां बुद्धिं या न प्रचोदयाद्य धीमहीं वाङ्मे वदामि सत्यं न वदाम्यसत्यं सत्योक्तिरेनं परिपातु मां मे श्रुतं च मा विस्मृति मेतु मातः तेजस्विमेतीदमजस्रमस्तु मामापर वेषमधीश्च देवि करोमि वीर्याणि समं सुहृद्भिर्विद्यापरा सा वधु मां प्रमादात् त्वं रक्ष मे प्राणशरीरकर्म ज्ञानेन्द्रियान्धः देवी देवि धर्मा मयि वैदिकास्ते निराकृधिर्मास्तुमिदकृपात्रे यच्छ्रूयते यत् खलु दृश्यते च तदस्तु पत्रं सकलं यजत्रे त्वां संस्तुवन्नस्तसमस्तरोक आयुषिवेदैव हितं नयानि अभिघ्नमायाद्विगविश्वतो मे ज्ञानं प्रसन्ना मम बुद्धिरस्तु न मेवसिन्तुं धुरितं समस्तम् त्वत्सेवयैवादितरामि देवी उर्वारुगम्बन्धनतो यथैव मुच्येय च कर्मपासात् त्वां त्रयम्बकां कीर्तिमधिं यजेयः सन्मार्गतो मां नय विश्व क्षीणायुषो मृत्युकतान् स्वशक्त्या दीर्घायुषो भीत बयान करोषि संगच्छ दस संवद दस सर्वान परोपकारैर् करतान् कुरुष्व मत्यो क्यहं पालिच पुत्तिरेव धर्मान पिज्यो व्यपराद कृष्ट हा दुर्लभं पुष्प सुमाल्यवत्सीर्नमितं रुजन्म यतापता वारि यता सघुस्वं वदं वत्सं तदा धावतु मां मनस्तेः विश्वानि पापानि विनाश्य मे यत् पत्रं शिभे देवि ददार्तिहन्द्री बहुक्तिभिक्किं विदिदस्त्वयाहं पुत्रस्य सुस्ते न च वेत्मि किञ्चित् आगच्छ बच्यानि मुखारविन्दं पदाम्बुजाभ्यां सततं नमस्ते श्रीमात्रे नमः दश नापत्य उन् प्रणामं देवी त्वदावास्यमिदं न किञ्चित् देवासुरसृक्पनरादिरूपविश्वात्मिघेते सततं नमोऽस्तु न जन्म धे घर्म च देवि लोकक्षेमायि जन्मानि तदासि मातः करोषि कर्माणि च निःस्पृहात्वं जगद्विधाधर्यै सततं नमस्ते तत्त्व पदं यद्ध्रुवमारुरुषुः भुमान् वृती निश्चलदे करोदि करोदिदीव्राणि तवांसि तस्मै नमस्ते जगदम्बिकायै त्वदाज्ञया ज्ञया वाद्यनिलो नलश्च ज्वलद्युदे दिद्युमनिःससि च निजै निजै घर्मभिरेव सर्वे त्वाम्भूजयन्ते वरदे नमस्ते भक्तिर्नवन्द्य यत एव देवी रागादिरोगो विभवाद्विमुक्ताः मर्त्यादयस्त्वत्पदमाप्नुवन्दे तस्यै नमस्ते भुवने सि मातः सर्वात्मना यो भजते त्वदं कृर् माया तवामुष्यसुखं तताति दुःखं च सा त्वद्विमुखस्य देवि मायादिनादे सततं नमस्ते दुःखं न दुःखं न सुखं सुखं च त्वत् विस्फृतिर्दुःखमहस्य भारं सुखं सदा त्वत्स्मरणं महेसि लोकाय देहि नमो नमस्ते पदन्तु धे देवि कृपाकडाक्षाः सर्वत्र वत्राणि भवन्धु नित्यं सर्वो विमृत्योरमृदत्वमेतुः नस्यन्द्वपत्राणि शिवे नमस्ते नमो नमस्ते किल शक्तियुक्ते नमो नमस्ते जगदां विदात्रि नमो नमस्ते करुणार्थसिद्धे नमो नमस्ते सकलार्तिहन्त्रे दुर्गे महालक्ष्मि नमो नमस्ते पत्रे महावाणी नमो नमस्ते कल्याणि मादङ्गि न मे भवानि सर्वस्वरूपे सततं नमस्ते यत्किञ्चिदज्ञातबहेत देवी नारायणीयं रचितं मयेतम् अभत्रनाचाय सतां हिताय तव प्रसादाय च नित्यमस्तु श्रीमात्रे नमः